स्वभावलाभादच्युतत्वादस्ति स्वभावः परस्वरूपेणाभावान् नास्ति स्वभावः निज निज नाना पर्यायेषु तदेवेदमिति द्रव्यस्योपलम्भान् नित्यस्वभावः तस्याप्यनेक पर्याय परिणामी तत्वादनित्यस्वभावः स्वभावानामेकाधारत्वादेकस्वभावः एकस्याप्यनेकस्वभावोपलम्भादनेकस्वभावः गुण गुण्यादिसंज्ञादिभेदादिभेदस्वभावः गुणगुण्यादेकस्वभावादभेदस्वभावः भावी काले परस्वरूपाकार भवनाद भव्यस्वभावः कालत्रेऽपि परस्वरूपाकार भवनाद भव्यस्वभावः पारिणामिक भाव प्रधानत्वेन परमस्वभावः प्रदेशादिगुणानां व्युत्पत्तिश्चेतनादि विशेष स्वभावानां च व्युत्पत्तिर्निगदितः धर्मापेक्षया स्वभावा गुणा न भवन्ति स्वद्रव्य चतुष्टयापेक्षया परस्परं गुणा स्वभावा भवन्ति द्रव्याण्यपि भवन्ति स्वभावादन्यथा भवनं विभावः शुद्धं केवल भावमशुद्धं तस्यापि विपरीतम् स्वभावस्याप्यन्यत्रोपचारादुपचरित स्वभावः साद्वेदः कर्मज स्वाभाविक भेदात् यथा जीवस्य मूर्तत्वं अचेतनत्वं यथा सिद्धात्मनां परज्ञतः परदर्शकत्वं एवमितरेषां द्रव्याणाम् उपचारो यथा संभवो ज्ञेयः दुर्नयेकान्त्यमारूढा भावानां स्वार्थिका हिते स्वार्थिकाश्च विपर्यस्ता सकलंका नयायतः तत्कथं तथाहि सर्वथैकान्तेन सद्रूपस्य न नियतार्थव्यवस्था संकरादिदोषत्वात् तथा सद्रूपस्य सकलशून्यता प्रसंगात् नित्यस्यैकरूपत्वादेकरूपस्यार्थक्रियाकारित्वाभावः अर्थक्रियाकारित्वाभावे द्रव्यस्याप्यभावः अनित्यपक्षेऽपि निरन्वयत्वात् अर्थक्रियाकारित्वाभावः अर्थक्रियाकारित्वाभावे द्रव्यस्याप्यभावः एक स्वरूपस्यैकान्तेन विशेषाभावः सर्वथैकरूपत्वात् विशेषाभावे सामान्यस्याप्यभावः अनेक पक्षेऽपि तथा द्रव्याभावो निराधारत्वात् आधाराधेयाभावाच्च भेद पक्षेऽपि विशेष स्वभावानां निराधारत्वादर्थक्रियाकारित्वाभावः अर्थक्रियाकारित्वाभावे द्रव्यस्याप्यभावः अभेद पक्षेऽपि सर्वेषामेकत्वं सर्वेषामेकत्वेऽर्थक्रियाकारित्वाभावः अर्थक्रियाकारित्वाभावे द्रव्यस्याप्यभावः भव्यस्यैकान्तेन पारिणामिकत्वात् द्रव्यस्य द्रव्यान्तरत्व प्रसंगात् शंकरादिदोषसंभवात् सर्वथा भव्यैकान्तेऽपि तथा शून्यता प्रसंगात् स्वरूपेणाप्यभवनात् स्वभावस्वरूपस्यैकान्तेन संसाराभावः विभावपक्षेऽपि मोक्षस्याप्यभावः सर्वथा चैतन्यमेवेत्युक्ते सर्वेषां शुद्धज्ञानि चैतन्यावाप्ति स्यात् तथा सति ध्यानं ध्येयं ज्ञानं ज्ञेयं गुरुशिष्याद्यभावः सर्वथा शब्दा सर्वप्रकारवाची अथवा सर्वकालवाची अथवा नियमवाची वा अनेकांत सापेक्षी वा यदि सर्वप्रकारवाची सर्वकालवाची अनेकांतवाची वा सर्वादिगणे पठनात् सर्वशब्द एवं विधश्चेत् तर्हि सिद्धं न समीहितम् अथवा नियमवाची चेत् तर्हि सकलार्थानां तव प्रतीति कथं स्यात् नित्यः अनित्यः एकः अनेकः भेदा अभेदा कथं प्रतीति स्यात् नियमित पक्षत्वात्
तथा चैतन्य पक्षेपि सकल चैतन्य उच्छेदा स्यात्। मूर्तस्यैकान्तेनात्मनो न मोक्षस्यावाप्ति स्यात्। सर्वथा मूर्तस्यापि तथात्मना संसार विलोपा स्यात्। एकप्रदेशस्यैकान्तेनाखण्ड परिपूर्णस्यात्मनोऽनेककार्यकारित्व एव हानि स्यात्। सर्वथा अनेक प्रदेशत्वेपि तथा तस्यानर्थकार्यकारित्वे स्वस्वभाव शून्यता प्रसंगात्। शुद्धस्यैकान्तेनात्मनो न कर्ममलकलङ्कावलेपा सर्वथा निरञ्जनत्वात्। सर्वथा शुद्धैकान्तेऽपि तथात्मनो न कदापि शुद्धस्वभावप्रसङ्गः तन्मयत्वात्। उपचरितैकान्त्यपक्षेऽपि नात्मज्ञता सम्भवति नियमितपक्षत्वात्। तथात्मनोऽनुपचरितपक्षेऽपि परज्ञतादीनां विरोधः स्यात्। नानास्वभावसंयुक्तं द्रव्यं ज्ञात्वा प्रमाणितः तच्च सापेक्षसिद्ध्यर्थं स्यान्नयमिश्रितं कुरुः। स्वद्रव्यादिग्राहकेणास्ति स्वभावः परद्रव्यादिग्राहकेण नास्ति स्वभावः। उत्पादव्ययगौणत्वेन सत्ताग्राहकेण नित्यस्वभावः। केनचित् पर्यायार्थिकेनानित्यस्वभावः। भेदकल्पनानिरपेक्षेणैकस्वभावः। अन्वयद्रव्यार्थिकेनैकस्याप्यनेकद्रव्यस्वभावत्वम्। सद्भूतव्यवहारेण गुणगुण्यादिभिर्भेदस्वभावः। भेदकल्पनानिरपेक्षेण गुणगुण्यादिभिर्भेदस्वभावः। परम भावग्राहकेण भव्याभव्यपारिणामिकस्वभावः। शुद्धाशुद्ध परम भावग्राहकेण चेतनस्वभावो जीवस्य। असद्भूतव्यवहारेण कर्मणो कर्मणोरपि चेतनस्वभावः। परम भावग्राहकेण कर्मणो कर्मणोरचेतनस्वभावः। जीवस्याप्य सद्भूतव्यवहारेण चेतनस्वभावः। परम भावग्राहकेण कर्मणो कर्मणोर्मूर्तस्वभावः। जीवस्याप्य सद्भूतव्यवहारेण मूर्तस्वभावः। परम भावग्राहकेण पुद्गलं विहाय इतरेषाममूर्तस्वभावः। पुद्गलस्योपचारादेवास्ति मूर्तत्वम्। परम भावग्राहकेण कालपुद्गलानामेकप्रदेशस्वभावत्वम्। भेदकल्पना निरपेक्षेणेतरेषां चाखण्डत्वादेकप्रदेशत्वम्। भेदकल्पना सापेक्षेण चतुर्णामपि नानाप्रदेशस्वभावत्वम्। पुद्गलाणोरुपचारितो नानाप्रदेशत्वं न च कालाणो स्निग्धरूपत्वाभावात् ऋजुत्वाच्च। अणोरमूर्तिकालस्यैकविंशतितमो भावो न स्यात्। परोक्षप्रमाणापेक्षया सद्भूतव्यवहारेण मूर्तत्वं पुद्गलस्य। शुद्धाशुद्धद्रव्यार्थकेन स्वभावविभावत्वम्। शुद्धद्रव्यार्थकेन शुद्धस्वभावः। अशुद्धद्रव्यार्थकेन शुद्धस्वभावः। असद्भूतव्यवहारेण उपचरितस्वभावः। सकलवस्तुग्राहकं प्रमाणं प्रमीयते परिच्छिद्यते वस्तुतत्त्वम् येन ज्ञानेन तत्प्रमाणम्। तद्वेधा सविकल्पेतरभेदात्। सविकल्पं मानसं तच्च चतुर्विधं मतिश्रुतावधिमनः पर्ययरूपम्। निर्विकल्पं मनोरहितं केवलज्ञानम्। प्रमाणेन वस्तु संगृहीतार्थिकांशो नया। श्रुतविकल्पो वा जातुरभिप्रायो वा नया। नाना स्वभावेभ्यो व्यावृत्ते कस्मिन् स्वभावे वस्तु नयति प्राप्नोतीति वा नया। सद्वेधा सविकल्प निर्विकल्प भेदात्। प्रमाणनयोर्निक्षेपणम् आरोपणं निक्षेपासानां स्थापनादिभेदेन चतुर्विधा। द्रव्यमेवार्थः प्रयोजनमस्येति द्रव्यार्थिकः। शुद्ध द्रव्यमेवार्थः प्रयोजनमस्येति शुद्ध द्रव्यार्थिकः। अशुद्ध द्रव्यमेवार्थः प्रयोजनमस्येति अशुद्ध द्रव्यार्थिकः। सामान्य गुणादयोनवय रूपेण द्रव्यमिति व्यवस्थापयतीति अन्वय द्रव्यार्थिकः।
स्वद्रव्यादिग्रहणमर्था प्रयोजनमश्येति स्वद्रव्यादिग्राहकः परद्रव्यादिग्रहणमर्था प्रयोजनमश्येति परद्रव्यादिग्राहकः परम भाव ग्रहणमर्था प्रयोजनमश्येति परम भाव ग्राहकः पर्याय एवार्था प्रयोजनमश्येति पर्यायार्थिकः अनादि नित्य पर्याय एवार्था प्रयोजनमश्येत्यनादि नित्य पर्यायार्थिकः सादि नित्य पर्याय एवार्था प्रयोजनमश्येति सादि नित्य पर्यायार्थिकः शुद्ध पर्याय एवार्था प्रयोजनमश्येति शुद्ध पर्यायार्थिकः अशुद्ध पर्याय एवार्था प्रयोजनमश्येति अशुद्ध पर्यायार्थिकः नैकं गच्छतीति निगमः निगमो विकल्पस्तत्र भवो नैगमः अभेद रूपतया वस्तुजातं संग्रहेणातीति संग्रहः संग्रहेण गृहीतार्थस्य भेद रूपतया वस्तु व्यवह्रियत इति व्यवहारः ऋजु प्राञ्जलं सूत्रयतीति ऋजुसूत्रः शब्दात् व्याकरणात् प्रत्ययद्वारेण सिद्धः शब्दः शब्दनयः परस्परेणाभिरूढः समभिरूढः शब्दभेदेप्यर्थभेदो नास्ति यथा शक्र इंद्रः पुरंदर इत्यादया समभिरूढः एवं क्रियाप्रधानत्वेन भूयत इत्येवं भूतः शुद्धः शुद्ध निश्चयौ द्रव्यार्थिकस्य भेदौ अभेदानुपचारिता वस्तु निश्चीयत इति निश्चयः भेदोपचारितया वस्तु व्यवह्रियत इति व्यवहारः गुणिनो संज्ञादि भेदाद भेदका सद्भूत व्यवहारः अन्यत्र प्रसिद्धस्य धर्मस्यान्यत्र समारोपणमसद्भूत व्यवहारः असद्भूत व्यवहार एवोपचारा उपचारादप्युपचारं या करोति सा उपचरिता सद्भूत व्यवहारः गुणिनो पर्याय पर्यायिनो स्वभाव स्वभाविनो कारक कारकिनोर्भेद सद्भूत व्यवहारस्यार्थः द्रव्ये द्रव्योपचारा पर्याये पर्यायोपचारा गुणे गुणोपचारा द्रव्ये गुणोपचारा द्रव्ये पर्यायोपचारा गुणे द्रव्योपचारा गुणे पर्यायोपचारा पर्याये द्रव्योपचारा पर्याये गुणोपचारा इति नवविधोपचारा सद्भूत व्यवहारस्यार्थो द्रष्टव्यः उपचारः पृथक् नयो नास्तीति न पृथक् कृतः मुख्याभावे सति प्रयोजने निमित्ते चोपचारा प्रवर्तते अथ अध्यात्मनयः उच्यन्ते पुनरप्यध्यात्मभाषया नया उच्यन्ते तावन् मूलनयौ द्वौ निश्चयो व्यवहारश्च तत्र निश्चयनयो भेदविषयो व्यवहारो भेदविषयः तत्र निश्चयो द्विविधा शुद्ध निश्चयो अशुद्ध निश्चयश्च तत्र निरुपाधिक गुण गुण्य भेद विषय का शुद्ध निश्चयो यथा केवल ज्ञानादयो जीव इति सोपाधिक विषयो शुद्ध निश्चयो यथा मति ज्ञानादयो जीव इति व्यवहारो द्विविधा सद्भूत व्यवहारो असद्भूत व्यवहारश्च तत्रैक वस्तु विषया सद्भूत व्यवहारः भिन्न वस्तु विषयो सद्भूत व्यवहारः तत्र सद्भूत व्यवहारो द्विविध उपचरितानुपचरित भेदात् तत्र सोपाधि गुण गुणिनोर भेद विषयः उपचरित सद्भूत व्यवहारो यथा जीवस्य मति ज्ञानादयो गुणः निरुपाधि गुण गुणोर भेद विषयो अनुपचरित सद्भूत व्यवहारो यथा जीवस्य केवल ज्ञानादयो गुणः असद्भूत व्यवहारो द्विविधा उपचरितानुपचरित भेदात् तत्र संश्लेष रहित वस्तु संबंध विषय उपचरिता सद्भूत व्यवहारो यथा देवदस्य धनमिति संश्लेष सहित वस्तु संबंध विषयो अनुपचरिता सद्भूत व्यवहारो यथा जीवस्य शरीरमिति इति सुखबोधार्थ आलाप पद्धति श्रीमद्देवसेन विरचित परिसमाप्तः।